ॐ श्रौत्रार्हन्ति चणैर्वण्णैर्महर्षिभिर्हरदिवं तोष्ठुज्यमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवृत्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमस्सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र भुवादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे एकसप्ततितमः पाठः गतपाठः प्रवृत्तः। अस्मिन् एकसप्ततितमे पाठे अस्माभिः लखि इख इखि ईखि वल्ग रगि लगि अगि वगि मगि तगि त्वगि श्रगि श्लगि इगि रिगि लिगि एते गत्यर्थकाः धातवः ये सन्ति तेषां रूपाणि उक्तानि। तत्र तत्र विशेषः अपि दृष्टः। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। तङ्गतीति लिटि ततङ्गततङ्गतुः त्वङ्गतीति लिटि तत्त्वङ्गतत्त्वङ्गतुः शृङ्गतीति लिटि षष्शृङ्ग षष्शृङ्गतुः लङ्गतीति लिटि षष्लङ्गतुः इङ्गतीति लिटि इङ्गाञ्चकार रिङ्गतीति लिटि रिरिङ्गतुः लिङ्गतीति लिटि लिलिङ्गतुः। एवं तत्र व्याख्यायाः एष च भागः अस्माभिः तत्र स्पृष्टः। समीचीनम्। अयं च एकसप्ततितमः पाठः भुवादिप्रकरणस्य अस्य प्रवृत्तः। अधुना तावत् तत्र द्वासप्ततितमः पाठः अस्य प्रकरणस्य अत्र आरब्धः भवति। तत्र किं कथय व्याख्याता इति पश्यामः। कथयति अथ खान्तेषु ऋखादिचतुर्णां मतान्तरसिद्धानाम् उदाहरणमाह। पूर्वं नाम तत्र लिगि पञ्चपञ्चाशदुत्तरशततमः धातुः अस्ति खलु लिगि इति गत्यर्थकेषु। ततः परं किमुक्तं तत्र मूले पूर्वं द्वितीयान्ताः 15 तृतीयान्तास्त्रयोदश इति खलु। तदनन्तरम् एका पङ्क्तिः अस्ति इह खान्तेषु रिख त्रख त्रिखि शिखि इत्यपि चतुरः केचन पठन्ति इति। सम्यक्। अतः तत्सम्बन्धीनि रूपाणि अथवा उदाहरणानि यानि भवन्ति तानि अत्र कथयन् अस्ति इति। सम्यक्। तेषां यद्यपि तद् मतान्तरेण तेषां तत्र पठनम् अस्ति। यद्यपि पञ्चपञ्चाशदुत्तरशततमः धातुः यः लिगि तत्र ग्रन्थकारेण एतेषां चतुर्णाम् अन्तर्भावः न कृतः वर्तते। यतोहि अग्रिमः धातुः युगि इति 55 पृथक्तया आरप्स्यते। एते केषाञ्चन अन्येषां मते अत्र पठ्यन्ते इति कृत्वा तेऽपि प्रदत्ताः धातवः। तेषाम् एकमेकं रूपमपि दत्तं। सम्यक्। कथयति रेखतीति शपि लघूपदगुणः इति कथयति। एवं खलु। तत्र रेखति इति रूपं सिद्धं भवति। तर्हि लटि कथं रूपाणि? रेखति रेखतः रेखन्ति रेखसि रेखतः रेखत्थ रेखामि रेखावः रेखामः। लिटि रिरेख इत्यस्ति। अभ्यासः ह्रस्वः भवति। एचिघ्रस्वादेशे इति सूत्रसहकारेण तत्र नाम ए इत्यस्य इ इति ह्रस्वत्वेन वर्णः आगच्छति इति च वयं जानीमः। अतः लिटि रिरेख रिरिखतुः रिरिखुः रिरेखिथ रिरिखथुः
रिरिखिथ रिरेख रिरेखिव रिरेखिम एवं रूपाणि अत्र नैव नैव रिरेख रिरिखिव रिरिखिम एवं खलु द्विवचने मध्यमपुरुषे रिरेखिथ रिरिखथुः रिरिख इति पुनः वदामि रिरेख रिरिखतुः रिरिखुः यथा द्विवचनं बहुवचने लघुपदगुणः न भविष्यति कित्वात् पुगन्तलघुपदस्य चित्यस्य निषेधः ङीति च इत्यनेन भवति कित्वञ्च असंयोगाल् लिट्कित् एवं खलु अतः रिरेखित मध्यमपुरुषे रिरेखिथ रिरिखथुः रिरिख रिरेख रिरिखिव रिरिखम एवं प्रयोगः अत्र अवगन्तव्यः अस्तु ततः लुट् रेखिता रेखितारो रेखितारः रेखितासि रेखितास्थः रेखितास्थ रेखितास्मि रेखितास्वः रेखितास्मः सम्यक् तदनन्तरं लृट् रेखिष्यति रेखिष्यतः रेखिष्यन्ति रेखिष्यसि रेखिष्यतः रेखिष्यतः रेखिष्यामि रेखिष्यावः रेखिष्यामः ततः लोट् रेखतु रेखतात् रेखतां रेखन्तु रेख रेखतात् रेखतं रेखत रेखानि रेखाव रेखाम तदनन्तरं लङ् अरेखत अरेखताम् अरेखन् अरेखः अरेखतम् अरेखत अरेखम् अरेखाव अरेखाम तदनन्तरं लिङ् रेखे रेखेतां रेखेयुः रेखेः रेखेतं रेखेत रेखेयं रेखेव रेखेम आशीर्लिङ् रिख्यात् रिख्यास्तां रिख्यासुः रिख्याः रिख्यास्तं रिख्यास्थ रिख्यासं रिख्यास्व रिख्यासं रिख्यास्व रिख्यास्म लुङ् अरेखित अरेखिष्टाम् अरेखिषुः अरेखीः अरेखिष्टम् अरेखिष्ट अरेखिषम् अरेखिष्व अरेखिष्म सम्यक् ततः लृङ् अरेखिष्यत् अरेखिष्यताम् अरेखिष्यन् अरेखिष्यः अरेखिष्यतम् अरेखिष्यत अरेखिष्यम् अरेखिष्याव अरेखिष्याम सम्यक् अग्रे तत्र तेषु चतुर्षु अग्रिमः धातुः कः पठितः त्रख इति तत्र कथयति व्याख्यातः त्रखति इति लिटि तत्राख तत्रखतुः तर्हि लटि कथं त्रखति त्रखतः त्रखन्ति त्रखसि त्रखतः त्रखथ त्रखामि त्रखावः त्रखामः लिटि तत्राख तत्रखतुः तत्रखुः एवं खलु तत्रखिथ तत्रखतुः तत्रख तत्राख तत्राख इति खलु अथवा तत्रख इत्येव तत्रख इति एवं खलु अग्रे अ इति आदेशः भवति खलु तर्हि उपधः वृद्धिः न स्यात् खलु अतः मध्यमपुरुषस्य बहुवचने तत्रख इत्येव खलु यतोहि तत्राख इत्यत्र तु णल् परतः भवति अतः उपधः वृद्धिः अदुपधयाः इत्यनेन सम्भवति प्रकृते तु थ इत्यस्य स्थाने अ इति आदेशः भवति अतः उपधः वृद्धिः न स्यात् तत्रख इति स्यात् एवं खलु उत्तमपुरुषे तत्राख तत्रख रूपद्वयं स्यादिति चिन्तयामि एवं खलु यतोहि णलुत्तमो वा इत्यनेन उत्तमः यः णल् सः विकल्पेन णिद्वद्भावं प्राप्नोति तत्राख तत्र इति धातुः खलु एषः नैव त्रख इति धातुः खलु अतः तत्राख तत्राख तत्रखिव तत्रखिम एवं खलु एत्वाभ्यासलोपस्तु न भवतः यतोहि असंयुक्तहल्मध्यस्थः अकारः नास्ति एवं खलु तत्राख तत्रखिव तत्रखिम अग्रे तत्र लुट् भवति त्रखिता त्रखितारो त्रखितारः त्रखितासि त्रखितास्थः त्रखितास्थः त्रखितास्थ त्रखितास्मि त्रखितास्वः त्रखितास्मः लृट् त्रखिष्यति त्रखिष्यतः त्रखिष्यन्ति त्रखिष्यसि त्रखिष्यतः त्रखिष्यतः त्रखिष्यामि त्रखिष्यावः त्रखिष्यामः लोट् त्रखतु त्रखतात् त्रखतां त्रखन्तु त्रखतात् त्रखतं त्रखत त्रखानि त्रखाव त्रखाम लङ्
अत्रखत् अत्रखताम् अत्रखन् अत्रखः अत्रखतम् अत्रखता अत्रखम् अत्रखाव अत्रखाम विधिलिङ् त्रखे त्रखेतां त्रखेयुः त्रखे त्रखेतं त्रखेत त्रखेयं त्रखेव त्रखेम आशीर्लिङ् त्रख्या त्रख्यास्तां त्रख्यासुः त्रख्याः त्रख्यास्तं त्रख्यास्त त्रख्यासं त्रख्यास्व त्रख्यास्म सम्यक् लुङ् लकारे रूपद्वयम् एवं खलु अतो ह्लादेर्लघोः अत्राखीत् अत्रखीत् अत्राखिष्टाम् अत्रखिष्टाम् अत्राखिषुः अत्रखिषुः अत्राखीः अत्रखीः अत्राखिष्टम् अत्राखिष्टम् अत्रखिष्टम् अत्राखिष्ट अत्रखिष्ट अत्राखिषम् अत्रखिषम् अत्राखिष्व अत्रखिष्व अत्राखिष्म अत्रखिष्म इति लुङि एवं खलु लृङि अत्रखिष्यत् अत्रखिष्यताम् अत्रखिष्यन् अत्रखिष्यः अत्रखिष्यतम् अत्रखिष्यत अत्रखिष्यम् अत्रखिष्याव अत्रखिष्याम सम्यक् ततः अग्रे तत्र चतुर्षु धातुषु अग्रिमः त्रिख इति धातु न त्रखि इति धातुः भवति एवं खलु सः इदित् अतः इदित्वात् नुम् अत्र विधेयः व्याख्याता कथयति त्रिङ्खति इति एवं खलु त्रिङ्खति त्रिङ्खति त्रिङ्खताः त्रिङ्खन्ति त्रिङ्खसि त्रिङ्खथः त्रिङ्खथ त्रिङ्खामि त्रिङ्खाव त्रिङ्खाम तदनन्तरं प्रकृते नाम अग्रे तत्र लकारान्तरं भवति लिट् भवति खलु अग्रे तत्र व्याख्याता कथयति लिटि तित्रिङ्ख तित्रिङ्खतुः नाम हलादिशेषः भविष्यति अतः तित्रिङ्ख तित्रिङ्खतुः तित्रिङ्खुः तित्रिङ्खिथ तित्रिङ्खतुः तित्रिङ्ख तित्रिङ्ख तित्रिङ्खिव तित्रिङ्खिम सम्यक् एवं खलु अग्रे लोट् लुट् लुट् त्रिङ्खिता त्रिङ्खितारौ त्रिङ्खितारः त्रिङ्खितासि त्रिङ्खितास्थः त्रिङ्खितास्थ त्रिङ्खितास्मि त्रिङ्खितास्वः त्रिङ्खितास्मः लृट् त्रिङ्खिष्यन् त्रिङ्खिष्यति त्रिङ्खिष्यतः त्रिङ्खिष्यन्ति त्रिङ्खिष्यसि त्रिङ्खिष्यतः त्रिङ्खिष्यथ त्रिङ्खिष्यामि त्रिङ्खिष्यावः त्रिङ्खिष्यामः लोट् त्रिङ्खतु त्रिङ्खतात् त्रिङ्खतां त्रिङ्खन्तु त्रिङ्खतात् त्रिङ्खतं त्रिङ्खत त्रिङ्खानि त्रिङ्खाव त्रिङ्खाम लङ् अत्रिङ्खत् अत्रिङ्खताम् अत्रिङ्खन् अत्रिङ्खः अत्रिङ्खतम् अत्रिङ्खत अत्रिङ्खम् अत्रिङ्खाव अत्रिङ्खाम आशीर्लिङ् नैव लिङ्गकारः त्रिङ्खे त्रिङ्खेतां त्रिङ्खेयो त्रिङ्खेः त्रिङ्खे तं त्रिङ्खे त त्रिङ्खेयं त्रिङ्खेव त्रिङ्खेम आशीर्लिङ्गि त्रिङ्ख्या त्रिङ्ख्यास्तां त्रिङ्ख्यासुः त्रिङ्ख्याः त्रिङ्ख्यास्तं त्रिङ्ख्यास्त त्रिङ्ख्यासं त्रिङ्ख्यास्व त्रिङ्ख्यास्म लुङ् अत्रिङ्खीत् अत्रिङ्खिष्टाम् अत्रिङ्खिषुः अत्रिङ्खीः अत्रिङ्खिष्टम् अत्रिङ्खिष्ट अत्रिङ्खिषि अत्रिङ्खिष्व अत्रिङ्खिष्म आशीर्लिङ् नैव लृङ् अत्रिङ्खिष्यत् अत्रिङ्खिष्यताम् अत्रिङ्खिष्यन् अत्रिङ्खिष्यः अत्रिङ्खिष्यतम् अत्रिङ्खिष्य अत्रिङ्खिष्यत अत्रिङ्खिष्यम् अत्रिङ्खिष्याव अत्रिङ्खिष्याम सम्यक् तदनन्तरं तेषु चतुर्षु अग्रे धातुः कः आसीत् शिखि इत्यपि केचित् पठन्ति इति उक्तं खलु अतः तत्र व्याख्याता कथयति शिङ्खति इति नाम इदित्वान्नं भवति लिटि शिशिङ्ख शिशिङ्खतुः सम्यक् तर्हि लटि कथं शिङ्खति शिङ्खतः शिङ्खन्ति शिङ्खसि शिङ्खथः शिङ्खथ शिङ्खामि शिङ्खावः शिङ्खामः सम्यक् लिटि तु शिशिङ्ख शिशिङ्खतुः शिशिङ्खुः शिशिङ्खिथ शिशिङ्खथुः शिशिङ्ख शिशिङ्ख शिशिङ्खिव शिशिङ्खिव शिशिङ्खिम सम्यक् अग्रे लुट् शिङ्खिता शिङ्खितारौ शिङ्खितारः शिङ्खितासि शिङ्खितास्थः शिङ्खितास्थ शिङ्खितास्मि शिङ्खितास्वः शिङ्खितास्मः लृट् शिङ्खिष्यति शिङ्खिष्यतः शिङ्खिष्यन्ति शिङ्खिष्यसि शिङ्खिष्यथः शिङ्खिष्यथ शिङ्खिष्यामि शिङ्खिष्यावः शिङ्खिष्यामः लोट्
शिङ्खतु शिङ्खतात् शिङ्खतां शिङ्खन्तु शिङ्खतात् शिङ्खतं शिङ्खता शिङ्खानि शिङ्खाव शिङ्खाम तदनन्तरं लङ् अशिङ्खत् अशिङ्खताम् अशिङ्खन् अशिङ्खः अशिङ्खतम् अशिङ्खता अशिङ्खम् अशिङ्खाव अशिङ्खाम विधिलिङ् शिङ्खेत् शिङ्खेतां शिङ्खेयुः शिङ्खेः शिङ्खेतं शिङ्खेत शिङ्खेयं शिङ्खेव शिङ्खेम आशीर्लिङ् शिङ्ख्यात् शिङ्ख्यास्तां शिङ्ख्यासुः शिङ्ख्याः शिङ्ख्यास्तं शिङ्ख्यास्त शिङ्ख्यासं शिङ्ख्यास्व शिङ्ख्यास्म लुङ् अशिङ्खीत् अशिङ्खिष्टाम् अशिङ्खिषुः अशिङ्खीः अशिङ्खिष्टम् अशिङ्खिष्ट अशिङ्खिषी नैव अशिङ्खिषम् अशिङ्खिष्व अशिङ्खिष्म अनन्तरं लृङ् अशिङ्खिष्यत् अशिङ्खिष्यताम् अशिङ्खिष्यन् अशिङ्खिष्यः अशिङ्खिष्यतम् अशिङ्खिष्यत अशिङ्खिष्यम् अशिङ्खिष्याव अशिङ्खिष्याम सम्यक् ततः अनन्तरं त्वगिकम्पने च इत्यस्ति चाद्गतौ सम्यक् अग्रिमः धातुः भवति एषः नाम पाणिना धातुपाठे पठितः धातुः इत पूर्वं तु चतुरः अस्माभिः मतान्तरेण उक्ताः त्रख इत्यतः आरभ्य शिख्यन्तः अधुना त्वगिकम्पने च मूले उक्तं नाम व्याख्याता कथयति चाद्गतौ नाम चकारात् गत्यर्थकः अपि अयं धातुः वर्तते इति त्वात्नुं भवति खलु अतः व्याख्याता कथयति त्वङ्गति तत्त्वङ्ग इति कथं लटि त्वङ्गति त्वङ्गतः त्वङ्गन्ति त्वङ्गसि त्वङ्गथः त्वङ्गथ इति तत्र एवं उत्तमपुरुषे त्वङ्गामि त्वङ्गाव त्वङ्गाम सम्यक् त्वङ्गामि त्वङ्गावः त्वङ्गाम सम्यक् आम् अस्तु अग्रे तत्र लिट् भवति खलु अस्तु लिटि तत्त्वङ्ग तत्त्वङ्गतुः तत्त्वङ्गुः तत्त्वङ्ग तत्त्वङ्गिथ तत्त्वङ्गथुः तत्त्वङ्ग तत्त्वङ्ग तत्त्वङ्गिव तत्त्वङ्गिम लुट् त्वङ्गिता त्वङ्गितारु त्वङ्गितारः त्वङ्गितासि त्वङ्गितास्थः त्वङ्गितास्थ त्वङ्गितास्मि त्वङ्गितास्वः त्वङ्गितास्मः लृट् त्वङ्गिष्यति त्वङ्गिष्यतः त्वङ्गिष्यन्ति त्वङ्गिष्यसि त्वङ्गिष्यथः त्वङ्गिष्यथः त्वङ्गिष्यामि त्वङ्गिष्यावः त्वङ्गिष्यामः लोट् त्वङ्गतु त्वङ्गतात् त्वङ्गतां त्वङ्गन्तु त्वङ्गता त्वङ्गतं त्वङ्गतात् त्वङ्गतां त्वङ्गतं त्वङ्गत त्वङ्गानि त्वङ्गाव त्वङ्गाम लङ् अत्वङ्गत् अत्वङ्गताम् अत्वङ्गन् अत्वङ्गः अत्वङ्गतम् अत्वङ्गेः त्वङ्गेतं त्वङ्गेत त्वङ्गेयं त्वङ्गेव त्वङ्गेस्त त्वङ्ग्यासं त्वङ्ग्यास्व त्वङ्ग्यास्म ततः लुङि तत्र अत्वङ्गीत् अत्वङ्गिष्टाम् अत्वङ्गिषुः अत्वङ्गीः अत्वङ्गिष्टाम् अत्वङ्गिष्टम् अत्वङ्गिष्ट अत्वङ्गिषम् अत्वङ्गिष्व अत्वङ्गिष्म लृङ् अत्वङ्गिष्यत् अत्वङ्गिष्यताम् अत्वङ्गिष्यन् अत्वङ्गिष्यः अत्वङ्गिष्यतम् अत्वङ्गिष्यत अत्वङ्गिष्यम् अत्वङ्गिष्याव अत्वङ्गिष्याम सम्यक् अग्रे 57 धातुः भवति जुगि नैव पूर्वं कश्चन दोषः जातः त्वगि कम्पने च इति 57 धातुः नास्ति परन्तु अत्रैव त्वगि इत्यपि धातुः पठितः खलु पश्यन्तु क्व पठितः इति चेत् एतेषु उखि उख उखि वख वखि मख मखि णख णखि रख रखि लख लखि इख इखि ईखि वल्गरगि लगि अगि वगि मगि तगि त्वगि एवम् 50 धातुः अस्ति खलु त्वगि एवं सः धातुः तत्र कम्पने अपि भवति इति भावः गत्यर्थकस्तु अस्ति कम्पनार्थकोऽपि वर्तते अतः सः 57 नास्ति सः पूर्वं पठितः सम्यक् अस्तु अधुना अग्रिमः धातुः आरब्धः भवति 57 धातुः युगि इति सम्यक् व्याख्याता कथयति त्रयोपि इदितः नाम
युगि जुगि बुगि एते त्रयः ये धातवः पठितः वर्तन्ते ते त्रयः अपि इदितः वर्तन्ते इति। एकमेकं रूपं दत्तवान् युङ्गति बुङ्गति जुङ्गति। तर्हि एकमेकं रूपं वयमपि साधयामः। व्याख्यात्रक्रमः इतस्ततः कृतः। युङ्गति जुङ्गति बुङ्गति इति वक्तव्यं, यतोहि मूले पूर्वं युगि दृश्यते, तदनन्तरं जुगि दृश्यते, सर्वान्ते बुगि दृश्यते, नाम एषु त्रिषु इदित्सु अस्तु। तर्हि इदित्वान्नं भविष्यति सर्वत्र, अतः युगि इत्यस्य वदामः रूपाणि आदौ। युङ्गति युङ्गतः युङ्गन्ति युङ्गसि युङ्गथः युङ्गथः युङ्गामि युङ्गावः युङ्गामः। लिटि युयुङ्ग युयुङ्गतुः युयुङ्गुः युयुङ्गिथ युयुङ्गथुः युयुङ्ग युयुङ्ग युयुङ्गिव युयुङ्गिम। अनन्तरं लुट् युङ्गिता युङ्गितारो युङ्गितारः युङ्गितासि युङ्गितास्थः युङ्गितास्थः युङ्गितास्मि युङ्गितास्वः युङ्गितास्मः। लृट् युङ्गिष्यति युङ्गिष्यतः युङ्गिष्यन्ति युङ्गिष्यसि युङ्गिष्यथः युङ्गिष्यथः युङ्गिष्यामि युङ्गिष्यावः युङ्गिष्यामः। लोट् युङ्गतु युङ्गतात् युङ्गतां युङ्गन्तु युङ्ग युङ्गतात् युङ्गतं युङ्गत युङ्गानि युङ्गाव युङ्गाम। लङ् अयुङ्गत् अयुङ्गता अयुङ्गताम् अयुङ्गन् अयुङ्गः अयुङ्गतम् अयुङ्गत अयुङ्गम् अयुङ्गाव अयुङ्गाम। विधिनिङ् युङ्गेत् युङ्गेतां युङ्गेयुः युङ्गेः युङ्गेतं युङ्गेत युङ्गेयं युङ्गेव युङ्गेम। आशीर्लिङ् युङ्ग्यात् युङ्ग्यास्तां युङ्ग्यासुः युङ्ग्याः युङ्ग्यास्म युङ्ग्यास युङ्ग्यासं युङ्ग्यास्व युङ्ग्यास्म। ततः लुङ् अयुङ्गीत् अयुङ्गिष्टाम् अयुङ्गिषुः अयुङ्गीः अयुङ्गिष्टम् अयुङ्गिष्ट अयुङ्गिषम् अयुङ्गिष्व अयुङ्गिष्म। लृङ् अयुङ्गिष्यत् अयुङ्गिष्यताम् अयुङ्गिष्यन् अयुङ्गिष्यः अयुङ्गिष्यतम् अयुङ्गिष्यत अयुङ्गिष्यम् अयुङ्गिष्याव अयुङ्गिष्याम। जुगि अस्ति अग्रिमः धातुः, सप्तपञ्चाशदुत्तरशततमः धातुः। तस्य जुङ्गति जुङ्गतः जुङ्गन्ति जुङ्गसि जुङ्गतः जुङ्गथः जुङ्गामि जुङ्गावः जुङ्गामः। लिट् जुजुङ्ग जुजुङ्गतुः जुजुङ्गुः जुजुङ्ग जुजुङ्गिथ जुजुङ्गिथ जुजुङ्गिव जुजुङ्ग जुजुङ्गिव जुजुङ्गिम। जुङ्गिता लोट् जुङ्गिता जुङ्गितारो जुङ्गितारः जुङ्गितासि जुङ्गितास्थः जुङ्गितास्थ जुङ्गितास्मि जुङ्गितास्वः जुङ्गितास्मः। लृट् जुङ्गिष्यति जुङ्गिष्यतः जुङ्गिष्यन्ति जुङ्गिष्यसि जुङ्गिष्यथः जुङ्गिष्यथः जुङ्गिष्यामि जुङ्गिष्यावः जुङ्गिष्यामः। लोट् जुङ्गतु जुङ्गतात् जुङ्गतां जुङ्गन्तु जुङ्ग जुङ्गतात् जुङ्गतं जुङ्ग जुङ्गत जुङ्गानि जुङ्गाव जुङ्गाम। लङ् अजुङ्गत् अजुङ्गताम् अजुङ्गन् अजुङ्गः अजुङ्गतम् अजुङ्गत अजुङ्गम् अजुङ्गाव अजुङ्गाम। लिङ् जुङ्गेत् जुङ्गेतां जुङ्गेयुः जुङ्गेः जुङ्गेतं जुङ्गेत जुङ्गेयं जुङ्गेव जुङ्गेम। आशीर्लिङ् जुङ्ग्यात् जुङ्ग्यास्तां जुङ्ग्यासुः जुङ्ग्याः जुङ्ग्यास्तं जुङ्ग्यास्त जुङ्ग्यासं जुङ्ग्यास्व जुङ्ग्यास्म। लुङ् अजुङ्गीत् अजुङ्गिष्टाम् अजुङ्गिषुः अजुङ्गीः अजुङ्गिष्टम् अजुङ्गिष्ट अजुङ्गिषम् अजुङ्गिषम् अजुङ्गिष्व अजुङ्गिष्म। लृङ् अजुङ्गिष्यत् अजुङ्गिष्यताम् अजुङ्गिष्यन् अजुङ्गिष्यः अजुङ्गिष्यतम् अजुङ्गिष्यत अजुङ्गिष्यम् अजुङ्गिष्याव अजुङ्गिष्याम। वुगि इत्यस्ति अग्रे, एवं खलु। बुगि बुगि क्वचित् वकारादिः अपि दृश्यते, क्वचित् पवर्गतृतीयादिः अपि दृश्यते। वयं तु अस्माकं पाठे यथा दृश्यमानं वर्तते तद्वत् पठामः। पवर्गतृतीयादिः बुङ्गति बुङ्गतः बुङ्गन्ति बुङ्गसि बुङ्गथः बुङ्गथ बुङ्गामि बुङ्गावः बुङ्गामः। अपि च वर्जनार्थाः एव एते वर्तन्ते। अस्तु। लिट् बुबुङ्ग बुबुङ्गतुः बुबुङ्गुः बुबुङ्ग बुबुङ्गिव बुबुङ्गिथ बुबुङ्गथुः बुबुङ्ग बुबुङ्ग बुबुङ्गिव बुबुङ्गिम। लुट् बुङ्गिता बुङ्गितारो बुङ्गितारः बुङ्गितासि बुङ्गितास्थः बुङ्गितास्थः बुङ्गितास्थ बुङ्गितास्मि बुङ्गितास्वः बुङ्गितास्मः। लृट् बुङ्गिष्यति बुङ्गिष्यतः बुङ्गिष्यन्ति बुङ्गिष्यसि बुङ्गिष्यथः बुङ्गिष्यथः बुङ्गिष्यामि बुङ्गिष्यावः बुङ्गिष्यामः। लोट् बुङ्गतु बुङ्गतात् बुङ्गतां बुङ्गन्तु बुङ्ग बुङ्गतात् बुङ्गतं बुङ्गत बुङ्गानि बुङ्गाव बुङ्गाम। लङ् अबुङ्गत् अबुङ्गताम् अबुङ्गन् अबुङ्गः अबुङ्गतम् अबुङ्गत अबुङ्गम् अबुङ्गाव अबुङ्गाम। विधिङ् बुङ्गेत् बुङ्गेतां बुङ्गेयुः बुङ्गेः बुङ्गेतं बुङ्गेत बुङ्गेयं बुङ्गेव बुङ्गेम। आशीर्लिङ् बुङ्ग्यात् बुङ्ग्यास्तां बुङ्ग्यासु बुङ्ग्याः बुङ्ग्यास्तं बुङ्ग्यास्त बुङ्ग्यासं बुङ्ग्यास्व बुङ्ग्यास्म। ततः तत्र
लुङ् अबुङ्कीत् अबुङ्गिष्टाम् अबुङ्गिषुः अबुङ्गीः अबुङ्गिष्टम् अबुङ्गिष्ट अबुङ्गिषम् अबुङ्गिष अबुङ्गिषम् अबुङ्गिष्व अबुङ्गिष्म मध्यमपुरुषस्य उक्तानि वा रूपाणि पुनः वदामि अबुङ्गीत् अबुङ्गिष्टाम् अबुङ्गिषुः अबुङ्गीः अबुङ्गिष्टम् अबुङ्गिष्ट अबुङ्गिषम् अबुङ्गिषुः अबुङ्गिषम् अबुङ्गिष्व अबुङ्गिष्म लृङि अबुङ्गिष्यत् अबुङ्गिष्यताम् अबुङ्गिष्यन् अबुङ्गिष्यः अबुङ्गिष्यतम् अबुङ्गिष्यत अबुङ्गिष्यम् अबुङ्गिष्याव अबुङ्गिष्याम सम्यक् अग्रे वर्तते घघ हसने हसनार्थपरः धातुः वर्तते व्याख्याता कथयति घघति मूलेपि रूपं लटः दत्तं घघति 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 घघतः घघन्ति घघसि घघथः घघथ घघामि घघावः घघामः कथयति अग्रे आम् णलि उपधः वृद्धिः केन अतोपधायाः जगहाघ जघगतुः नाम तदेव तत्र अभ्यासे चर्चा घकारस्य क ख ग घ च छ ज झ एवं जकारस्य तत्र जष्ट्वेन घकारः आगच्छति जकारस्य वस्तुतः आदौ झकारः भवति झकारस्य तदनन्तरं नाम क ख ग घ कु अस्ति खलु कुहोश्चुः च छ ज झ झकारः आगच्छति तस्य झकारस्य अभ्यासे चर्चितेन जकारः आगच्छति इति भावः सा च प्रक्रिया पूर्वम् असकृत तत्तद्धातौ पठिता वर्तते भवतु आम् तर्हि कथं रूपाणि अग्रेपि कथयति लिण्निमित्तादेशादित्वात् ये त्वाभ्यासलोपौ न नाम लिटं निमित्तीकृत्य प्रकृते आदेशः जायन्ते खलु घकारस्य स्थाने चकारः खलु लभ्यते अतः एत्वाभ्यासलोपौ नात्र भवत इति भावः अतः जघाघ जघगतुः जघगुः किं बहुवचने जघगुः मध्यमपुरुषस्य एकवचने जघघिथ जघगथुः जज जजघ एवं खलु जजघ अथवा जजाघ इति बहुवचने तद् वृद्धिः न भवति खलु वृद्धेः तत्र निमित्तानि एव न सन्ति अतः जजघ एवं किल ततः तत्र उत्तमपुरुषस्य एकवचने णलुत्तमो वा इति स्मर्तव्यं सम्यक् तत्र जजघ जजा क्षन्तव्यं जघघ जघाघ जघघिव जघगिम एवं रीत्या रूपाणि सम्यक् अस्तु ततः तत्र कः लकारः अग्रे लोट् लकारः घघिता क्षन्तव्यं लुट् लकारः घघिता घघितारौ घघितारः घघितासि घघितास्थः घघितास्थ घघितास्मि घघितास्वः घघितास्मः तदनन्तरं लृट् लकारः घघिष्यति घघिष्यतः घघिष्यन्ति घघिष्यसि घघिष्यतः घघिष्यथ घघिष्यामि घघिष्यावः घघिष्यामः लोट् घघतु घघतात् घघतां घघन्तु घघ घघतात् घघतं घघत घगानि घगाव घगाम लङ् अघघत् अघघताम् अघगन् अघगः अघगतम् अघगत अघगम् अघघाव अघगाम घघेत लिङ् घघेत घघेतां घगेयुः घगेः घगेतं घगेत घगेयं घगेव घगेम आशीर्लिङ् घग्यात् घग्यास्तां घग्यासुः घग्याः घग्यास्तं घग्यास्त घग्यासं घग्यास्व घग्यास्म लुङितो अतो हलादेर्लघोः इति स्मर्तव्यम् अघाघीत् अघगीत् अघाघिष्टाम् अघाघिष्टाम् अघघिष्टाम् अघाघिषुः अघघिषुः अघाघीः अघघीः अघाघिष्टम् अघघिष्टम् अघाघिष्ट अघघिष्ट अघाघिषम् अघघिषम् अघाघिष्व अघघिष्व अघाघिष्म अघघिष्म एवम् 18 रूपाणि लुङि लृङि अघघिष्यत् अघघिष्यताम् अघघिष्यन् अघघिष्यत् अघघिष्यः अघघिष्यतम् अघघिष्यत अघघिष्यम् अघघिष्याव अघघिष्याम सम्यक् अग्रे अस्ति मूले व्याख्याता इङ्गितं करोति मघिमण्डन इति मूले पश्यन्तु मघिमण्डने मण्डनार्थे भवति
कस्यचित् विभूषणं मण्डनम् अथवा कस्यचित् विषयविशेषस्य समर्थनविशेषः मण्डनं खण्डनम् इत्यस्य विपरीतं वा। अस्तु, तत्र व्याख्यात्रा कथितम् इति त्वान्नुमित्याह मङ्घतीति ममङ्घतुः मूले मङ्घति। तर्हि कथं लटि मङ्घति मङ्घतः मङ्घन्ति मङ्घसि मङ्घतः मङ्घता मङ्घामि मङ्घाव मङ्घामः मङ्घावः मङ्घामः। तदनन्तरम् वर्तते लिट् व्याख्यात्रारूपद्वयं दत्तं ममङ्घ ममङ्घतुः बहुवचने ममङ्घुः ममङ्घिथ ममङ्घतुः ममङ्घ ममङ्घ ममङ्घिव ममङ्घिम। लुट् मङ्घिता मङ्घितारो मङ्घितारः मङ्घितासि मङ्घितास्थः मङ्घितास्थ मङ्घितास्मि मङ्घितास्वः मङ्घितास्मः। लृट् मङ्घिष्यति मङ्घिष्यतः मङ्घिष्यन्ति मङ्घिष्यसि मङ्घिष्यतः मङ्घिष्यथ मङ्घिष्यामि मङ्घिष्यावः मङ्घिष्यामः। लोट् मङ्घतु मङ्घतात् मङ्घतां मङ्घन्तु मङ्घ मङ्घतात् मङ्घतं मङ्घता मङ्घानि मङ्घाव मङ्घाम। लङ् अमङ्घत् अमङ्घताम् अमङ्घन् अमङ्घः अमङ्घतम् अमङ्घत अमङ्घम् अमङ्घाव अमङ्घाम। लिङ् मङ्घेत् मङ्घेतां मङ्घेयो मङ्घेय मङ्घेतं मङ्घेत मङ्घेयं मङ्घेव मङ्घेम। आशीर्लिङ् मङ्घ्यात् मङ्घ्यास्तां मङ्घ्यासुः मङ्घ्याः मङ्घ्यास्त मङ्घ्यास्त मङ्घ्यासं मङ्घ्यास्व मङ्घ्यास्म। ततश्च लुङ् अमङ्घीत् अमङ्घिष्टाम् अमङ्घिषुः अमङ्घीः अमङ्घिष्टम् अमङ्घिष्ट अमङ्घिषम् अमङ्घिष्व अमङ्घिष्म। लृङ् अमङ्घिष्यत् अमङ्घिष्यताम् अमङ्घिष्यन् अमङ्घिषः अमङ्घिष्यतम् अमङ्घिष्यत अमङ्घिष्यम् अमङ्घिष्याव अमङ्घिष्याम। सम्यक्। इति षष्ट्युत्तरशततमः धातुः। अग्रे एकषष्ट्युत्तरशततमः धातुः कः? सिघि। सिघि अस्माकं हिमाचलप्रदेशस्य तत्र सोलनजनपदे अस्य धातोः साक्षादेव श्रवणं भवति। स्त्रियां शीघ्याय अर्थात् झटिति आगच्छ इति आगच्छेत् इति पुल्लिङ्गे शीघ्रः इति वदन्ति। नाम तत्र श्रवणम् अस्ति अस्य। अस्तु, शीघि आघ्राणे इति उच्यते। नैव नैव, परन्तु तत्र तु शीघ्रार्थे वर्तते। सत्यं सत्यं सत्यं, तत्र अर्थान्तरे वर्तते। नैव नैव, प्रान्तीयभाषायाम् अर्थान्तरे वर्तते, अत्र तु आघ्राणे अर्थे वर्तते। परन्तु शीघ्रम् इत्यत्रापि कश्चन धातुः द्रष्टव्यः एव खलु। अतः तत्र यः धातुः सः तत्र लोकेषु श्रूयते इति वा तत्र चिन्तनीयं भवतु। एवं रीत्या सर्वत्रापि मातृभाषासु अथवा प्रान्तभाषासु कथञ्चित् संस्कृतसम्बन्धः तु भवत्येव। अस्तु, अग्रे नाम आघ्राणार्थे वर्तते इति। आघ्राणं च नाम नासिकेन्द्रियव्यापारविशेषः। अस्तु, व्याख्याता कथयति शिङ्घति शिशिङ्घ इति। अस्तु, कथं रूपाणि? लटि शिङ्घति शिङ्घतः शिङ्घन्ति शिङ्घसि शिङ्घथः शिङ्घता शिङ्घामि शिङ्घावः शिङ्घामः। तदनन्तरं लिट् शिङ्घ शिशिङ्घ शिशिङ्घतुः शिशिङ्घुः शिशिङ्घिथ शिशिङ्घतुः शिशिङ्घ शिशिङ्घ शिशिङ्घिव शिशिङ्घिम। लोट् शिङ्घिता शिङ्घितारो शिङ्घितारः शिङ्घितासि शिङ्घितास्थः शिङ्घितास्थ शिङ्घितास्मि शिङ्घितास्वः शिङ्घितास्मः। लृट् शिङ्घिष्यति शिङ्घिष्यतः शिङ्घिष्यन्ति शिङ्घिष्यसि शिङ्घिष्यथः शिङ्घिष्यथः शिङ्घिष्यामि शिङ्घिष्यावः शिङ्घिष्यामः। लोट् शिङ्घतु शिङ्घतात् शिङ्घतां शिङ्घन्तु शिङ्घ शिङ्घतात् शिङ्घतं शिङ्घत शिङ्घानि शिङ्घाव शिङ्घामः। लङ् अशिङ्घत् अशिङ्घताम् अशिङ्घन्
अशिङ्घः अशिङ्घतम् अशिङ्घत अशिङ्घम् अशिङ्घाव अशिङ्घाम विधिलिङ् शिङ्घेत शिङ्घेतां शिङ्घेयु शिङ्घेः शिङ्घेतं शिङ्घेत शिङ्घेयं शिङ्घेव शिङ्घेम आशीर्लिङ् शिङ्घ्यात् शिङ्घ्यास्तां शिङ्घ्यासुः शिङ्घ्याः शिङ्घ्यास्तं शिङ्घ्यास्ता शिङ्घ्यासं शिङ्घ्यास्व शिङ्घ्यास्म लुङ् अशिङ्घीत् अशिङ्घिष्टाम् अशिङ्घिषुः अशिङ्घिः अशिङ्घिष्टम् अशिङ्घिष्टा अशिङ्घिषम् अशिङ्घिष्व अशिङ्घिष्म लृङ् अशिङ्घिष्यत् अशिङ्घिष्यताम् अशिङ्घिष्यन् अशिङ्घिष्यः अशिङ्घिष्यतम् अशिङ्घिष्यता अशिङ्घिष्यम् अशिङ्घिष्याव अशिङ्घिष्याम सम्यक् अग्रे कथयति व्याख्याता फक्कादयः 50 गताः नाम फक्कादयः 50 धातवः एतावता अत्र सम्पन्नाः भवन्ति ये च परस्मैपदिनः आसन् इत्युक्तं सम्यक् इदानीम् अग्रे उच्यते किमुच्यते चेत् मूले पश्यन्तु अथ च वर्गीयान्ताः तत्रानुदात्तेत 21 नाम इतः परं च वर्गीयान्ताः 21 धातवः अस्माभिः पठ्यन्ते इमे तत्र अनुदात्तेतः वर्तन्ते अतः अनुदात्तङ्गित आत्मनेपदमिति स्मर्तव्यम् आत्मनेपदव्यवस्था च सर्वा अपि इदानीं मनसि आनेया सम्यक् तद्वद्रूपाणि भविष्यन्ति तत्र 62-तमः धातुः वर्तते वर्चदीप्तौ इति व्याख्याता कथयति वर्चदीप्ताविधि दीप्तिः प्रकाशः तर्हि कथं रूपाणि एकं रूपं मूले प्रदत्तं वर्तते वर्चते अन्यानि रूपाणि अस्माभिः अत्र ज्ञेयानि वर्चते वर्चेते वर्चन्ते वर्चसे वर्चेथे वर्चध्वे वर्चे वर्चावहे वर्चामहे लिटि वर्च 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 एतत् प्रत्ययः लादेशः तस्य स्थाने ए वर्च वर्च ए ववर्च ए ववर्चे ववर्चे ववर्चाते ववर्चिरे ववर्चिषे ववर्चाथे ववर्चिद्वे ववर्चे ववर्चिवहे ववर्चिमहे लोटि वर्चिता वर्चितारु वर्चितारः वर्चितासे वर्चितासाथे वर्चिताद्वे वर्चिताहे वर्चितास्वेहे वर्चितास्महे सम्यक् लृटि वर्चिष्यते वर्चिष्यते वर्चिष्यन्ते वर्चिष्यसे वर्चिष्यते वर्चिष्यथे एवं खलु वर्चिष्यते वर्चिष्येते वर्चिष्यन्ते वर्चिष्यसे वर्चिष्येथे वर्चिष्यध्वे वर्चिष्ये वर्चिष्यावहे वर्चिष्यामहे लोट् वर्चतां वर्चतां वर्चेतां वर्चन्तां वर्चस्व वर्चेतां वर्चध्वं वर्चै वर्चावहै वर्चामहै लङ् अवर्चत अवर्चेताम् अवर्चन्त अवर्चथाः अवर्चेथाम् अवर्चध्वम् अवर्चे अवर्चावहि अवर्चामहि सम्यक् लिङ् वर्चेत वर्चेयातां वर्चेरन् वर्चेथाः वर्चेयाथां वर्चेध्वं वर्चेय वर्चेवहि वर्चेमहि तदनन्तरम् आशीर्लिङ् वर्चिशीष्ट वर्चिषीयास्तां वर्चिषीरन् वर्चिशीष्ठाः वर्चिषीयास्तां वर्चिषीध्वं वर्चिषीय वर्चिषीवहि वर्चिषीमहि लुङ् अवर्चिष्ट अवर्चिषाताम् अवर्चिषत अवर्चिष्ठाः अवर्चिषाथाम् अवर्चिध्वम् अवर्चिषि अवर्चिष्वहि अवर्चिष्महि ततश्च लृङ् अवर्चिष्यत अवर्चिष्येताम् अवर्चिष्यन्त अवर्चिष्यथाः अवर्चिष्येथाम् अवर्चिष्यध्वम् अवर्चिष्ये अवर्चिष्ये अवर्चिष्यावहि अवर्चिष्यामहि सम्यक् इति वर्चधातोः रूपाणि अस्माभिः अत्र उक्तानि अग्रे गच्छामः कथयति व्याख्याता शच सेचन इति मूले पश्यामः शच सेचने सेवने च सेचनक्रियायामपि अयं धातुः वर्तते सेवनार्थे सेवनक्रियार्थे अपि एषः धातुः वर्तते सम्यक् सेचनं नाम तदेव क्षरणविशेषः जलेन तत्र शिचक्षरणे इति धातुः अस्ति खलु स एव स्यात् तत्र सेचने इत्यत्र चिन्तयामि अर्थविस्ताराय सकृत्
कोशमपि पश्यामः। सेचनं क्षरणं तदेव शिचक्षरणे इति धातुः। सेकः इति वा। अस्तु। आं तर्हि तत्र व्याख्याता किं कथयति? अच्परकसादित्वात् शोपदेशोऽयं शोपदेशः वर्तते। धात्वादेशः साहित्यनेन सकारः अस्य स्थाने भवति इति भावः। ततः स्वरितेत्सु शचसमवाये इति वक्ष्यते। अग्रे उभयपदी अस्ति सः तु कः शचसमवाये अयं तु शचसेचने सेवने च इति स्मर्तव्यम्। अतः तत्र लटि कथं रूपाणि? सचते सचेते सचन्ते सचसे सचेथे सचध्वे सचे सचावहे सचामहे। सम्यक्। तत्र मूले सेचे इत्युक्तं कथयति व्याख्याता कथयति सेच इति नाम सत्त्वस्य लिण्निमित्तत्वाभावात् आदेशादित्वे अपि एत्वाभ्यासलोपौ नाम अत्र धात्वादेशत्सः इति यः प्रवृत्तः सः लिटिन्नमिति कृत्य न प्रवृत्तः। अतः एत्वाभ्यासलोपौ अत्र भवत एव। सम्यक्। अतः परस्मैपदेषु तत्र अवधानं कुर्मः। प्रथमपुरुषस्य एकवचने एत्वाभ्यासलोपौ न भवतः। कुतः? यतोहि तत्र कितपरकत्वं न लभ्यते। णित् अस्ति तत्र परतः। सम्यक्। अपि च प्रकृते तु कितपरकत्वम् असंयोगात् लिट् कित् इत्यत्र सर्वत्र वर्तते। एवं खलु? अपि च तद् अपित् लिट् कित्वत् स्यात्। अतः परस्मैपदेषु तु तिप् सिप् मिप् एते त्रयः कित्वं न भजन्ते। अतः तत्र एत्वाभ्यासलोपौ एकवचने न भवति। अत्र तु सर्वत्र भवति। एकवचने किं, बहुवचने द्विवचने किं, बहुवचने किं, सर्वत्र भवति। यदि अत एकः मध्यनादेशादेर् इत्यस्य निमित्तानि सर्वाणि सन्ति तर्हि अत्र वर्तन्ते। अतः सर्वत्र भविष्यत्येव। अतः कथं सेचे सेचाते सेचिरे थलि च सेटि सेचिषे सेचाथे सेचिध्वे सेचे सेचिवहे सेचिमहे एवं रूपाणि। सम्यक्। ततः लुट् सच्चिता सचितारौ सचितारः सचितासे सचितासाथे सचिताध्वे सचितास्वहे सचितास्महे सचितास्वहे सचिताहे सचितास्वहे सचितास्महे इति लुट् लट्। सचिष्यते सचिष्येते सचिष्यन्ते सचिष्यसे सचिष्येथे सचिष्यध्वे सचिष्ये सचिष्यावहे सचिष्यामहे। ततः लोट् सचतां सचतां सचेतां सचन्तां सचस्व सचेतां सचध्वं सचै सचावहै सचामहै। लङ् असचता असचेताम् असचन्त एवं खलु? असचथाः असचते असचेताम् असचध्वम् असचे असचावहि असचामहि। सम्यक्। विधिनिङ् सचेत सचेयातां सचेरन् सचेः सचेयातां सचेध्वं सचेय सचेवहि सचेमहि। आशिरिङ् सचिशीष्ट सचिशीयास्तां सचिशीरन् सचिशीष्ठाः सचिशीयास्तां सचिशीध्वं सचिशीय सचिशीवहि सचिशीमहि। लुङ् असचिष्ट असचिषाताम् असचिषत असचिष्ठाः असचिषाथाम् असचिषध्वम् असचिड्ध्वं नैव पुनः वदामि असचिष्ट असचिषाताम् असचिषत असचिष्ठाः असचिषाथाम् असचिध्वम् असचिषि असचिष्वहि असचिष्महि। कः अग्रिमः लकारः? अन्तिमः लृङ् असचिष्यत असचिष्यताम् असचिष्येताम् असचिष्यन् असचिष्यन्त असचिष्यथाः असचिष्येथाम् असचिष्यध्वम् असचिष्ये असचिष्यावहि असचिष्यामहि। सम्यक्। अग्रे कथयति व्याख्याता तु अग्रे गतः दम्भशाठ्यं चेति ततः पूर्वम् अन्यदपि वर्तते।
व्याख्याता क्वत्यं विषयं कथयन्नस्ति दम्भशाठ्यं चेति लोचशचषेचे बन्धने कचि मच्चि सः तु मुचि कल्कने तस्मिन् विषये कथयन्नस्ति कल्कनं दम्भः शाठ्यञ्च ततः पूर्वं तु अन्यदपि बहु किमपि अस्माभिः नाम अन्येपि धातवः सन्ति तेषां रूपाणि आदौ वदन्तः अत्र यावता गच्छामः ततः परं पश्यामः अस्तु आम् अग्रे धातुः वर्तते चतुष्षष्ट्युत्तरशततमः धातुः कः लोचृ इति दर्शने अयं दर्शनार्थे भवति तर्हि लटि लोचते लोचेते लोचन्ते लोचसे लोचेते लोचध्वे लोचे लोचावहे लोचामहे लीटः एकं रूपं मूले प्रदत्तं वर्तते किं लुलोचे अन्यानि रूपाणि कथं लुलोचे लुलोचाते लुलोचिरे लुलोचिषे लुलोचाथे लुलोचिध्वे लुलोचिषे नैव लुलोचे लुलोचिवहे लुलोचिमहे लोट् लोचिता लोचितारो लोचितारः लोचितासि लोचिता नः लोचितासे लोचितासाथे लोचिताध्वे लोचिताहे लोचितास्वहे लोचितास्महे लृट् लोचिष्यते लोचिष्यते लोचिष्येते लोचिष्यन्ते लोचिष्यसि लोचिष्येथे लोचिष्यद्वे लोचिष्ये लोचिष्यावहे लोचिष्यामहे लोट् लोचतां लोचेतां लोचन्तां लोचस्व लोचेथां लोचध्वं लोचै लोचावहै लोचामहै लङ् अलोचत अलोचेताम् अलोचन्त अलोचः अलोचः अलोचेथाम् अलोचध्वम् अलोचे अलोचावहि अलोचामहि एवं खलु लङ् विधिलिङ्गि लोचेत लोचेयातां लोचेरन् लोचेथाः लोचेयाथां लोचेध्वं लोचे लोचा लोचेय लोचेवहि लोचेमहि आशीर्लिङ्गि लोचिशिष्ट लोचिषीयास्तां लोचिषीरन् लोचिशिष्ठाः लोचिषीयास्तां लोचिषीध्वं लोचिषीय लोचिषीवहि लोचिषीमहि ततः लुङि अलोचिष्ठ अलोचिषाताम् अलोचिषत अलोचिष्ठाः अलोचिषाथाम् अलोचिध्वम् अलोचिषि अलोचिष्वहि अलोचिष्महि लृङि अलोचिष्यत अलोचिष्येताम् अलोचिष्यन्त अलोचिष्यथाः अलोचिष्येथाम् अलोचिष्यध्वम् अलोचिष्ये अलोचिष्यावहि अलोचिष्यामहि इत्यस्य रूपम् अत्र लृङि मध्यमपुरुषस्य बहुवचने अलोचिष्यध्वम् इत्येव खलु तत्र दर्शनार्थकः अयं धातुः नाम अलोचिष्यध्वम् तत्र सत्यं कथञ्चित् इकारः आगच्छेत् इति तु निमित्तं नास्ति एवं खलु अपि च ध्वं यः वर्तते तस्य च नाम ध्वमः यः ध्वं यः वर्तते तस्य इडागमः तु न शङ्क्यः एवं खलु अलोचिष्यध्वम् इति कथयामः खलु कथं तत्र प्रक्रिया आसीत् स्मर्तव्यम् स्य विकरणप्रत्ययः लोच् इति धातुः ध्वं प्रत्ययः नाम तत्र लिट् भवति नैव लृङ् भवति लृङः सत्यम् आर्धधातुकत्वमेव नास्ति तर्हि कथं वा तत्र इडागमः स्यात् भवतु आर्धधातुकस्य एव खलु इडागमः भवति अयं न च लिट् अयं तु लृङ् अस्तु शङ्का छिन्नशङ्कः अहम् अस्तु अग्रे शच नाम पञ्चषष्ट्युत्तरशततमः धातुः वर्तते शच व्यक्तायां वाचि इत्यस्ति तर्हि तस्य लिटः रूपं प्रदत्तं वर्तते लटः आदौ वदामः शचते शचेते शचन्ते शचसे शचेथे शचध्वे शचे शचावहे शचामहे इति एत्वाभ्यासलोपं मत्वा कथयति शेचे तर्हि कथं रूपाणि शेचे शेचाते शेचिरे शेचिषे शेचाथे शेचिध्वे शेचे शेचिवहि शेचिमहे लोट् नैव लुट् शचिता शचितारो शचितारः शचितासे शचितासाथे शचिताध्वे शचिताहे शचितास्वहे शचितास्महे ततश्च लृट्
शचिष्यते शचिष्येते शचिष्यन्ते शचिष्यसे शचिष्येते शचिष्यध्वे शचिष्ये शचिष्यावहे शचिष्यामहे। लोट शचतां शचेतां शचन्तां शचतां शचेतां शचन्तां शचस्व शचेतां शचध्वं शचै शचावहि शचामहे। लङ् अशचत अशचेताम् अशचन्त अशचथाः अशचेथाम् अशचध्वम् अशचे अशचावहि अशचामहि। एवं खलु। लिङ् शचेत शचेयातां शचेरन् शचेथाः शचेयाथां शचेध्वं शचेया शचेवहि शचेमहि। आशीर्लिङ् शचिशीष्ट शचिशीयास्तां शचिशीरन् शचिशीष्ठाः शचिशीयास्तां शचिशीध्वं शचिशीय शचिशीवहि शचीमहि शचिशीमहि। लुङ् अशचिष्ट अशचिषाताम् अशचिषत अशचिष्ठाः अशचिषाथाम् अशचिध्वम् अशचिषि अशचिष्वहि अशचिष्महि। लृङ् अशचिष्यत अशचिष्येताम् अशचिष्यन्त अशचिष्यथाः अशचिष्येथाम् अशचिष्यध्वम् अशचिष्ये अशचिष्यावहि अशचिष्यामहि। सम्यक्। इति शच धातोः विशेषः। मूले अग्रे धातुः वर्तते श्वचा इति। एवं खलु। अतः अस्यापि रूपाणि पश्यामः। तत्र अयं परन्तु धातुः गत्यर्थकः वर्तते। सप्तषष्ट्युत्तरशततमः एषः धातुः भवति। सम्यक्। आं तर्हि रूपद्वयं मूले दत्तं वर्तते। अपि च इदितपि वर्तते, तदपि स्मर्तव्यं। नैव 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 इदित् अग्रिमः अस्ति। अयं तु अदित् नाम अकारः इत् अस्य वर्तते। अस्तु, तर्हि श्वच इति अस्ति। अनुदात्ते वर्तते खलु। अतः श्वच तस्य एकं रूपं दत्तं वर्तते, श्वचते तावदेव। अस्य एव रूपाणि आदौ वदामः। तर्हि श्वचते श्वचेते श्वचन्ते श्वचसे श्वचेथे श्वचध्वे श्वचे श्वचावहे श्वचामहे। लिटि कथं शश्वचे इति भवति वा? अभ्यासकार्यादिकं कृत्वा शश्वचे शश्वचाते शश्वचिरे शश्वचिषे शश्वचाथे शश्वचिध्वे शश्वचे शश्वचे शश्वचिवहे शश्वचिमहे। तदनन्तरं लिट् नैव लोट् क्षन्तव्यं लुट् श्वचिता श्वचितारो श्वचितारः श्वचितासि श्वचितास्थः श्वचितास्थ नैव नैव आत्मनेपदम् अत्र। अतः श्वचितासे श्वचितासाथे श्वचिताध्वे उत्तमपुरुषे श्वचिताहे श्वचितास्वहे श्वचितास्महे। तदनन्तरं लृट्लकारः श्वचिष्यते श्वचिष्येते श्वचिष्यन्ते श्वचिष्यसे श्वचिष्यध्वे नैव श्वचिष्यसे श्वचिष्येथे श्वचिष्यध्वे श्वचिष्ये श्वचिष्यावहे श्वचिष्यामहे। लोट् श्वचतां श्वचेतां श्वचन्तां श्वचस्व श्वचेथां श्वचध्वं श्वचे श्वचै श्वचावहै श्वचामहै। लङ् अश्वचत अश्वचेताम् अश्वचन्त अश्वचथाः अश्वचेथाम् अश्वचध्वम् अश्वचे अश्वचावहि अश्वचामहि। तदनन्तरं तत्र लिङ् श्वचेत श्वचेतां श्वचेयुः श्वचेथाः श्वचेथां श्वचेध्वं श्वचेय श्वचेवहि श्वचेमहि। आशीर्लिङ् श्वचिशीष्ट श्वचिशीयास्तां श्वचिशीध्वं श्वचिशीय श्वचिशीयास्तां श्वचि नैव पुनः वदामि श्वचिशीष्ट श्वचिशीयास्तां श्वचिशीरन् श्वचिशीष्ठाः श्वचिशीयास्तां श्वचिशीध्वं श्वचिशीय श्वचिशीवहि श्वचिशीमहि। लुङ् अश्वचिष्ट अश्वचिषाताम् अश्वचिषद अश्वचिष्ठाः अश्वचिषाथाम् अश्वचिध्वम् अश्वचिषि अश्वचिष्वहि अश्वचिष्महि। तदनन्तरं लृङ् अश्वचिष्यत अश्वचिष्येताम् अश्वचिष्यन्त अश्वचिष्यथाः अश्वचिष्येथाम् अश्वचिष्यध्वम् अश्वचिष्ये अश्वचिष्यावहि अश्वचिष्यामहि। सम्यक्। तदनन्तरम् अग्रे श्वचि इत्यपि धातुः वर्तते। तस्य एकं रूपं दत्तं वर्तते श्वञ्चते। अयम् इदित् वर्तते। अतः कथं
लटि श्वञ्चते श्वञ्चेते श्वञ्चन्ते श्वञ्चसे श्वञ्चेथे श्वञ्चद्वे श्वञ्चे श्वञ्चावहि श्वञ्चे श्वञ्चावहे श्वञ्चामहे। लिटि शश्वञ्चे शश्वञ्चाते शश्वञ्चिरे शश्वञ्चिषे शश्वञ्चाथे शश्वञ्चिद्वे शश्वञ्चे शश्वञ्चिवहे शश्वञ्चिमहे। तदनन्तरं लुट् श्वञ्चिता श्वञ्चितारो श्वञ्चितारः श्वञ्चितासे श्वञ्चितासाथे श्वञ्चिताद्वे श्वञ्चितासे श्वञ्चितास्वहे श्वञ्चितास्महे। ततः लृट् श्वञ्चिष्यते श्वञ्चिष्येते श्वञ्चिष्यन्ते श्वञ्चिष्यसे श्वञ्चिष्येथे श्वञ्चिष्यद्वे श्वञ्चिष्ये श्वञ्चिष्यावहे श्वञ्चिष्यामहे। ततः लोट् श्वञ्चतां श्वञ्चेतां श्वञ्चन्तां श्वञ्चस्व श्वञ्चेथां श्वञ्चध्वं श्वञ्चे श्वञ्चै श्वञ्चावहै श्वञ्चामहै। लङ् अश्वञ्चत अश्वञ्चेताम् अश्वञ्चन्त अश्वञ्चन्त अश्वञ्चथाः अश्वञ्चेथाम् अश्वञ्चध्वम् अश्वञ्चे अश्वञ्चावहि अश्वञ्चामहि। ततः तत्र लिङ् एवं खलु विधिलिङ् लकारः इत्यर्थः। श्वञ्चेत श्वञ्चेयातां श्वञ्चेरन् श्वञ्चेथाः श्वञ्चेयाथां श्वञ्चेध्वं श्वञ्चेय श्वञ्चेवहि श्वञ्चेमहि। आशीर्लिङ् श्वञ्चिशीष्ट श्वञ्चिषीयास्तां श्वञ्चिषीरन् श्वञ्चिशीष्ठाः श्वञ्चिषीयास्तां श्वञ्चिषीध्वं श्वञ्चिषीय श्वञ्चिषीवहि श्वञ्चिषीमहि। ततः लुङ् अश्वञ्चिष्ट अश्वञ्चिषाताम् अश्वञ्चिषत अश्वञ्चिष्ठाः अश्वञ्चिषाथाम् अश्वञ्चिध्वम् अश्वञ्चिषि अश्वञ्चिष्वहि अश्वञ्चिष्महि। आशीर्लिङ् नैव अन्ते लृङ् लकारः अश्वञ्चिष्यत अश्वञ्चिष्येताम् अश्वञ्चिष्यन्त अश्वञ्चिष्यथाः अश्वञ्चिष्येथाम् अश्वञ्चिष्यध्वम् अश्वञ्चिष्ये अश्वञ्चिष्यावहि अश्वञ्चिष्यामहि। सम्यक्। तदनन्तरं धातुः दृश्यते मूले कच कचबन्धने अष्टषष्ट्युत्तरशततमः धातुः कचबन्धने कचते इति एकं रूपम्। अन्यत् नाम अयमपि अदित् वर्तते, अतः प्रकृते रूपाणि कचते कचेते कचन्ते एवं खलु। ततः कचसे कचेथे कचद्वे कचे कचावहे कचामहे एवं खलु। लटि कच कच ए क कच ए च कच ए चकचे एवं खलु। एवं रूपाणि लिटि लिटि क्षन्तव्यः लटि तु उक्तानि लिटि एवं रूपाणि। तर्हि कथं चकचे चकचाते चकचिरे चकचिषे चकचाथे चकचिद्वे चकचे चकचिवहे चकचिमहे। सम्यक्। लोटि चकिता कच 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 धातुः अस्ति खलु। कचिता कचितारो कचितारः कचितासे कचितासाथे कचिताद्वे कचितासे कचितास्वहे कचितास्महे। लृटि कचिष्यते कचिष्येते कचिष्यन्ते कचिष्यसे कचिष्येथे कचिष्यद्वे कचिष्ये कचिष्यावहे कचिष्यामहे। लोटि कचतां कचतां कचेतां कचन्तां कचस्व कचेतां कचध्वं कचे कचावहि कचामहि। कचै कचावहै कचामहै। लङि अचकत अचकेतां नैव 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 अकचत अकचेताम् अकचन्त अकचथाः अकचेथाम् अकचध्वम् अकचे अकचावहि अकचामहि। विधिलिङि कचेत कचेयातां कचेरन् कचेथाः कचेयातां कचेध्वं कचेय कचेवहि कचेमहि। आशीर्लिङि कचिशीष्ट कचिषीयास्तां कचिषीरन् कचिशीष्ठाः कचिषीयास्तां कचिषीध्वं कचिषीय कचिषीवहि कचिषीमहि। तदनन्तरं लुङ् लकारः खलु। अकचिष्ट अकचिषाताम् अकचिषत अकचिष्ठाः तदनन्तरं लृङ् अकचिष्यत अकचिष्येताम् अकचिष्यन्त अकचिष्यथाः अकचिष्येथाम् अकचिष्यध्वम् अकचिष्ये अकचिष्यावहि अकचिष्यामहि। एवं रूपाणि वदिष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। अत्रैव मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहरदिवं तोष्टुयमानोऽप्ययगोचराः एवञ्च। अतः नमः सर्वेभ्यः श्रोतृभ्यः।